वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। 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 वन्दे वाञ्छितलाभाय
वन्देवाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय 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 चन्द्रार्द्रकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय
चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय
चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्।
वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं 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 वन्दे वाञ्छितलाभाय
चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्द्रकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं।